extremely sorry, Kusuma. No, no, My it's fine. extremely sorry. We take 5 minutes extra then. Okay. Chalo. Let's start session with meditation. Megyan Mudra. Sit straight. Close your eyes. Take deep breath in. 3 times Omkar mantra. सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। नारायणी नमोऽस्तु ते। नारायणि नमोऽस्तु ते। नारायणी नमोऽस्तु ते। Yes, rub your hands, put on your eyes, slowly open your eyes. Let's start the revision from the first shloka. Okay. ॐ श्री दुर्गायै नमः। अथ श्री दुर्गाष्टोत्तरशतनाम स्तोत्रम्। That is a Durgashtottara Shatanam Stotram. अथ दुर्गाष्टोत्तरशतनाम स्तोत्रम्। ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्व कमलानने। यस्य प्रसादमात्रेण दुःखा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचनी। आर्या दुर्गा जया चात्या त्रिनेत्रा शूलधारिणी। पिनाकधारिणी चित्ता चण्डघण्टा महातपाः। मनोबुद्धिरहङ्कारा चित्तरूपा चिताचितिः। Again, Mano सर्वमन्त्र Buddhirahankara. We didn't take Ahankara differently. Mano Buddhirahankara Chittarupa Chitachitihi. मनोबुद्धिरहङ्कार मनोबुद्धिरहङ्कार Buddhirahankara. it is ahankar or Hankara. Hankara. Mano ahankara. Buddhirahankara. Okay. मनोबुद्धिर्हङ्कार चित्तरूपा चिताचितिः। सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी। अनन्ता भावनी भव्या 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 सदा गतिः। शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा। सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी। अपर्णानेकवर्णा च पाटलावती। पट्टाम्बरपरिधाना कलमञ्जीररञ्जनी। अमेय विक्रमा क्रूरा सुन्दरी सुरसुन्दरी। वनदुर्गा च मातङ्गी मतङ्गिता। ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा। चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषकृतिः। विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिधा। बहुला प्रेम सर्ववाहना। निशुम्भ शुम्भ हननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्ड विनाशिनी। सर्वासुरविनाश च सर्वधानवघातिनी।
सर्वशास्त्रमयी सत्या सर्वस्थ्रधारिणी तथा। वेरी गुड, वेरी नाइस। अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी। अनेकशस्त्रहस्ता च अनेकस्त्रस्य धारिणी। अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी। अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। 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 वेरी गुड। अनेक शस्त्रहस्त्रा च अनेकास्त्रस्य धारिणी। अनेक शस्त्रहस्त्रा च अनेक अस्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। कुमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढा चैव प्रौढा च अप्रौढ चैव प्रौढा च अप्रौढा चैव प्रौढा च अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदाः। वृद्धमाता बलप्रदा। वृद्धमाता बलप्रदाः। वृद्धमाता बलप्रदः। महोदरी मुक्तकेशी महोदरी मुक्तकेशी। घोररूपा महाबला। घोररूपा महाबला। घोररूपा महाबला। घोररूपा महाबला। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। अप्रौढा अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। महोदरी मुक्तकेशी घोररूपा महाबला। महोदरी मुक्तकेशी घोररूपा महाबला। महोदरी मुक्तकेशी घोररूपा महाबला। महोदरी मुक्तकेशी घोररूपा महाबला। वेरी गुड। अग्निज्वाला रौद्रमुखी रौद्रमुखी। अग्निज्वाला रौद्रमुखी। कालरात्रिस्तपस्विनी। कालरात्रिस्त्वस् कालरात्रिस्तपस्विनी। अग्निज्वाला रौद्रमुखी रौद्रमुखी सॉरी अग्नि अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। नारायणी भद्रकाली नारायणी भद्रकाली। विष्णु जलोदरी। विष्णुमाया जलोदरी। नारायणी भद्रकाली विष्णुमाया जलोदरी। नारायणी भद्रकाली विष्णुमाया जलोदरी। वेरी गुड।
अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोधरी नारायणी भद्रकाली विष्णुमाया जलोदरी वेरी शिवदूती कराली च शिवदूती कराली च अनंता परमेश्वरी अनंता परमेश्वरी शिवदूती कराली च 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 अनंता परमेश्वरी कात्यायनी सावित्री प्रत्यक्षा ब्रह्मवादिनी I think your voice is Okay. very low now. कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी कात्यायनी च सावित्री प्रत्यक्ष ब्रह्मवादिनी अगेन कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी कात्यायनी च सावित्री प्रत्यक्ष ब्रह्मवादिनी शिवदूती कराली च अनंता परमेश्वरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी वेरी गुड य इदं प्रपठे नित्यम् या इदं प्रपटे नित्यम् य इदं प्रपठे नित्यम् या इदं प्रपटे नित्यम् दुर्गानाम शताष्टकम् दुर्गानाम शताष्टकम् दुर्गानाम शताष्टकम् दुर्गानाम शताष्टकम् य इदं प्रपठे नित्यम् दुर्गानाम शताष्टकम् या इदं प्रपटे नित्यम् दुर्गानाम शताष्टकम् नासाध्यं विद्यते देवी नासाध्यं विन्द्यते देवी that is vidyate नासाध्यं विद्यते देवी नासाध्यं विन्द्यते देवी not vidyate there is a n in your book हाँ विद्यते विद्यन् नो vidyte or vidyate what is there विद्यते राइट that is a विद्यते vidyate not vidyate नासाध्यं विद्यते देवी नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती त्रिषु लोकेषु पार्वती नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती य इदं प्रपठे नित्यं दुर्गानाम शताष्टकम् या इदं प्रपटे नित्यं दुर्गानाम शताष्टकम् नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायाम् धनं धान्यं सुतं जायाम्
धनं धान्यं सुतं जायाम् धनं धान्यं सुतं जायाम् अयं हस्तिनमेव च हयं हस्तिनमेव च हयं हस्तिनमेव च हयं हस्तिनमेव च धनं धान्यं सुतं जायाम् हयं हस्तिनमेव च धनं धान्यं सुतं जाया हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते चतुर्वर्गं तदा चान्ते that is चतुर्वर्गं तथा चान्ते चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम् लभेन्मुक्तिं च शाश्वतीम् लभेन्मुक्तिं च शाश्वतीम् लभेन्मुक्तिं च शाश्वतीम् धनं धान्यं सुतं जायां हयं हस्तिनमेव च धनं धान्यं सुतं जाय हयं हस्तिनमेव च धनं धान्यं सुतं जायां हयं हस्तिनमेव च धनं धान्यं सुतं जाय हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम् चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम् वेरी गुड कुमारीं पूजयित्वा तु कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् ध्यात्वा देवीं सुरेश्वरीम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् पूजयेत् परया भक्त्या पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम् पठे नाम शताष्टकम् पठेन्नाम शताष्टकम् पठे नाम शताष्टकम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम् पूजयेत् परया भक्त्या पठे नाम शताष्टकम् तस्य सिद्धिर्भवेत् देवी सत्यसिद्धिर्भवे देवी तस्य सिद्धिर्भवेत् देवी तस्य सिद्धिर्भवे देवी सर्वे सुरवरैरपि सर्वैः सुरवरैरपि सर्वैः सुरवरैरपि सर्वैः सुरवरैरपि राजानो दासतां यान्ति राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् राज्यश्रीमवाप्नुयात् राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् राजानो दासतां यान्ति राजश्रियमवाप्नुयात् तस्य सिद्धिर्भवेत् देवी सर्वैः सुरवरैरपि तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि तस्य सिद्धिर्भवेत् देवी सर्वैः सुरवरैरपि तस्य सिद्धिर्भवे देवी सर्वैः सुरवरैरपि
राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् राजानो दासतां यान्ति राजश्रियमवाप्नुयात् राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् राजानो दासतां यान्ति राजश्रियमवाप्नुयात् वेरी गुड this shloka again in different line गोरोचनालक्त ककुङ्कुमेन गोरोचनालक्तककुङ्कुमेन गोरोचनालक्त ककुङ्कुमेन गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण सिन्दूरकर्पूरमधुत्रयेन सिन्दूरकर्पूरमधुत्रयेण सिन्दूरकर्पूरमधुत्रयेन विलिख्य यन्त्र विधिना विधिज्ञो विलिख्य यन्त्र विधिन विधिज्ञो विलिख्य यन्त्रं विधिना विधिज्ञो विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः भवेत् सदा धारयते पुरारिः भवेत् सदा धारयते पुरारिः भवेत् सदा धारयते पुरारिः विलिख्य यन्त्र विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः विलिख्य यन्त्र विधिना विधिज्ञो भवेत् भवेत् सदा धारयते पुरारिः ककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण गोरोचनालक्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेन विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः विलिख्य यन्त्र विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः वेरी गुड भौमावास्यानि शामग्रे होमावास्यानि शामग्रे चन्द्रे शतभिषाङ्गते चन्द्रे शतभिषाङ्गते चन्द्रे शतभिषाङ्गते चन्द्रे शतभिषाङ्गते लिख्य प्रपठेत् स्तोत्रम् विलिख्या प्रापटे विलिख्या प्रापटेत् स्तोत्रम् स भवेत् सम्पदां पदम् स भवेत् सम्पदां पदम् स भवेत् सम्पदां पदम् स भवेत् सम्पदां पदम् भौमावास्यानि शामग्रे चन्द्रे शतभिषाङ्गते भौमावास्यानि शामग्रे चन्द्रे शतभिषाङ्गते भौमावास्यानि शामग्रे चन्द्रे शतभिषाङ्गते भौमावास्यानि शामग्रे चन्द्र शतभिषाङ्गते चन्द्रे चन्द्रे शतभिषाङ्गते चन्द्रे शतभिषाङ्गते लिख्य प्रपठेत् स्तोत्रम् स भवेत् सम्पदां पदम्
विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् विलिख्य sorry भौमावास्या निशामग्रे चन्द्रे शतभिषाङ्गते होमावास्यानि शामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् विलिख्य प्रापठेत् स्तोत्रं स भवेत् सम्पदां पदम् इति श्री विश्वसारतन्त्रे इति श्री विश्वसारतन्त्रे दुर्गाष्टोत्तर दुर्गाष्टोत्तर शतनामस्तोत्रं समाप्तम् शतनामस्तोत्रं समाप्तम् इति श्री विश्वसारतन्त्रे दुर्गाष्टोत्तर शतनामस्तोत्रं समाप्तम् इति श्री विश्वासारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम् दुर्गाष्टोत्तर शतनामस्तोत्रं समाप्तम् दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम् Very good. Suri, repeat from 11 to 21 all shlokas. Okay. सर्वासुरविनाशा च सर्वदानवघातिनी सर्वशास्त्रमयी सत्या सर्वस्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकस्त्रस्य धारिणी कुमारीं चैव कन्या च कैशोरी युवती यतिः अप्रौढ चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवधूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी या इदं प्रापटे नित्यं दुर्गा नाम शताष्टकम् न साध्यं विन्द्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं चायं हयं हस्तिनमेव च चतुर्वर्गं तदा चान्ते लभेन्मुक्तिं च शाश्वतीम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् भरया भक्त्या पठे नाम शताष्टकम् तस्य सिद्धिर्भवेत् देवी सर्वा हि सुरवरैरपि राजानो दासतां यान्ति राजश्रियमवाप्नुयात् गोरोचनालत्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्य विधिख्यो भवेत् सददारयते पुरारिः भौमावास्यानि शामग्रे चन्द्रे शतभिषां गते विलिख्या प्रापटेत् स्तोत्रं स भवेत् सम्पदां पदम् इति श्री विश्वासारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम्. Very nice. Very good. One more time that last one shloka. भौमावास्यानि शामग्रे चन्द्रे शतभिषां गते विलिख्या प्रापटेत् स्तोत्रं स भवेत् सम्पदां पदम्. Very good. So our meaning is from 79. Aneka Shastra Dharini. Aneka Shastra Dharini. No. Previous one also. No, I take that meaning. So Aneka Shastra Dharini means the Devi who hold lots of astra weapons in her hand.
So Anek Shastra Dharini, processor of many missiles weapons. And Kumari, no sorry, Aneka Shastrastra, Anekastrasya Dharini. And she also hold lots of astra in her hand. Kumari, she is a unmarried girl. Chaika Kanya, who take the lots of avatar. So Chaika Kanya. Then Aika Kanya, that is a Kaishori, Yuvati, Yatihi. All the meaning are same. Ki Yuvati, unmarried girl, Kaishori, small girl. So all meaning are same. Then Aprauda, who get never old. That is a Aprauda, who has a ever same age. She didn't got old. So Aprauda. Then Vaprauda. Aprauda, then Vaprauda. Who is old? Vaprauda, who is a old. That is a Prauda. Vriddha Mata, she is a old mother. That is a Vriddha Mata. Balaprada, the store of the strength, who gave us lot of strength. So Mahabala and Balaprada, who gave us lot of strength. Mahodari, the gigantic abdomen which stored the universe. She had a big abdomen. In it, she hold the full universe. So next is Mahodari, Muktakeshi having the open hairs. So Muktakeshi. Ghora Rupa having the fierce outlook, very dangerous outlook also. Mahabala, who have the immense strength in herself. Agnijwala, who is a great like a fire. She is a capacity like of a fire. So she is a poignant like a fire. Then Raudramukhi, having the fierce face like a universe destroying the Rudra. She has a face of the Rudra also. Kalaratris Tapasvini. Kalaratri, she is a Devi of Kalaratri and Tapasvini. She is a great Tapasvini. She do the tapasya, that Tapasvini. Narayani, she is a Narayani, Bhadrakali. Bhadrakali is also, she has the roop of Kali, so Bhadrakali also. Vishnu Maya, she has the, she give the Maya to the Vishnu. Vishnu Maya. Jalodari, a god of eternal universe, that is a Jalodari. Shiva Duti, she is a Duta of Lord Shiva. Karali, she is a fierce. And Ananta, she is a immeasurable. We not able to measure her. Ananta. Parameshwari, she is a higher in above all the god. Parameshwari. Katyayani, she is a goddess of means unmarried girl again. Katyayani. Savitri, she is a roop of Saraswati also. So Savitri. Pratyaksha means only she is a proof of anything. Pratyaksha. Brahmavadini. So she is a again roop of Saraswati, Brahmavadini. Ya idam prapathen nityam. If we recite this stotra, nitya means daily. Durga Nama Shatashtakam. What we read? Durga Nama Shatashtakam means Ashtaka. Ashtaka means 108 name of Lord Durga. Nasadhyam vidyate devi. And all the bad things are removed from our life. Trishulokeshu Parvati. We are doing the, if we are reciting this name of 108 name of Lord Durga, it is the same as to do the worship of Ma Parvati. So every bad things are removed from our life. Dhanam Dhanyam Sutam Jaya. Those who daily read this one Durga Sutra, nothing is impossible in this 3 words for them. And Dhanam Dhanyam Sutam Jayam, they receive benefits like the wealth, luxury, offspring, and all things. And Sutam Jaya, Hastina Mevacha. Hasti means they got, means in that time, the people who are very rich, they have the elephants and horses in their property. So they tell ki the people get elephants and all 4 things in their life. Chaturvargam means 4 kind of people got 4 kind of things like dharma, artha, kama, moksha, and at the end
Lobhan muktin cha shashwatim. At the end, they get the liberate at the end. That is the meaning. Then we next we read that Kumarim Pujayitva tu Dhyatva Devi Sureshwarim. Kumarim, having the prayed by the meditate upon the Devi Kumari. Kumari her name. Dhyatvam Devi Sureshwarim, and goddess of the demigoddess. Sureshwarim means Sura means gods, and Ishwari, she is a main god above all the god. She is a goddess of the god. Sureshwarim. Puja yet paraya bhaktya. If we puja, if we worship her with the great devotion, Pathen Nama Shatastakam, using this stotra. Tasya Siddhir. The next slok is depend on it. Tasya Siddhir Bhavet Devi. So, Bhavet Devi, Sarve Surer Vapi. The king who prays in above manner and attain the perfection, attain the siddhis in his life, in his kingdom. If the simple person also read that, they get all things in their life. And if the king also read this thing, so he attains in the perfect of siddhis in his kingdom. Rajano dasatam yanti rajya shriyam vapnuyat. The splendor back from everyone, including the demigods, to that the god. Then next shloka we read that is Stuti of Lord Durga. Goro Chalanata Kumkumena means the person who do the puja of Mata with Gorochan, Laksha, Kumkum, Sindura, Karpura, Madhutrayena, Sindura, Karpura, all the things of the worship. And Madhu means our honey. And if people do puja with all of things and Vilikya Yantra Vidhina Vidikyo. Vilikya Yantra means that Sri Yantra. If he stapit that Yantra and do the worship of Lord Durga with these all things, Bhavet Sada Dharayate Purari. So he become a person like a Shiva, and at the end he got the liberation. And last one is Bhumya Vasya Nishamagre Chandra Shata Visham Gatehe. The one who rides and recite this stotra during the Brahma new moon. New moon means Purnima. Bhaumavasya. No, sorry, Bhaumavasya. That is a new moon. New moon. And at the night, at the time of night, he attains every worldly luxury. The person got all luxury in his life when he recite this stotra in the time of Bhaumavasya Nishamagre. Okay? Okay. So you have any doubt, any questions? No, all good. So in 4 days, you complete the 2 stotras. Very nice. You have very nice grasping. Very good. Keep it up. So you easily complete this whole stotra very fast if you do practicing and reciting nicely. So we complete this very fast. Okay, I mean, I'm also planning to do it very fast because a new project will be start for me, so that it would be very tough to spend some time on this. So right now Okay. I'm like somewhat free. Yes. Now, all depend on your dedication. How much you dedicate here, now automatically you got results. Yeah. Okay. Chalo. See you on Monday. Today is Thursday. So see you on Monday. Jai Shri Krishna. Take care. Jai Shri Krishna, thank you.